ॐ प्रद्युम्न उवाच कृष्णानुज महाभाग रोहिणी तनय प्रभो किंचित् स्तोत्रं मम ब्रूहि यज्जप्त्वा निर्भयो भवम्। श्रीबलदेव उवाच सुरासुरगुरुर्ब्रह्म पातु मां जगतः पतिः। अथोंकारवषट्कारौ सावित्री विधयस्त्रयः ऋचो यजूंसि सामानि छन्दांस्याथर्वणानि च चत्वारस्त्वखिला वेदाः सरहस्याः सविस्तराः पुराणमितिहासश्चाखिलान्युपखिलानि च अङ्गान्युपाङ्गानि तथा व्याख्यातानि च पान्तु माम्। पृथिवी वायुराकाशमापो ज्योतिश्च पञ्चमम् इन्द्रियाणि मनोबुद्धिस्तथा सत्त्वं रजस्तमः व्यानो दानौ समानश्च प्राणोपानश्च पञ्चमः वायवः सप्त चैवान्ये ये स्वायत्तमिदं जगत् मरीचिः अंगिरात्रिश्च पुलस्त्यः पुलः क्रतुः भृगुर्वसिष्ठो भगवान् पान्तु ते मां महर्षयः। कस्यपाद्याश्च मुनयश्चतुर्दश दिशो दश नरनारायणौ देवौ सगणौ पान्तु मां सदा। रुद्राश्चैकादश प्रोक्ता आदित्या द्वादशैव तु अष्टौ च वसवो देवा अश्विनौ दौ प्रकीर्तितौ। ह्रीः श्रीर्लक्ष्मीः स्वधा पुष्टिर्मेधा तुष्टिः स्मृतिर्धृतिः अदितिर्दितिर्धनुश्चैव सिंहिका दैत्यमातरः। हिमवान् हेमकूटश्च निषदः श्वेतपर्वतः ऋषभः पारियात्रश्च विन्ध्यो वैडूर्यपर्वतः सह्योदयश्च मलयो मेरुमन्दरदुर्धराः क्रौञ्च कैलासमैनाकाः पान्तु मां धरणीधराः। शेषश्च वासुकिश्चैव विशालाक्षश्च तक्षकः एलापत्रः शुक्लवर्णः कम्बलास्वतराबुभौ हस्तिभद्रः पिटरकः करकोटकधनञ्जयौ तथा पूरणकश्चैव नागश्च करवीरकः सुमनास्यो दधिमुखस्तथा शृङ्गारपिण्डकः मणिनागश्च भगवान् त्रिषु लोकेषु विश्रुतः नागराढधिकर्णश्च तथा हारिद्रकोपरः। ये ते चान्ये च बहवो ये चान्ये नानुकीर्तिताः भूधराः सत्यधर्माणः पान्तु मां भुजगेश्वराः। समुद्राः पान्तु चत्वारो गंगा च सरितांबरा सरस्वती चंद्रभागा शतद्रुर्देविका शिवा द्वारावती विपाशा च सरयूर्यमुना तथा कल्मासी च रथोस्मा च बाहुधा च हिरण्यदा प्लक्षा चेक्षुमती चैव स्रवन्ती च बृहद्रथा ख्याता चर्मण्वती चैव पुण्या चैव वधूसरा। एताश्चान्याश्च सरितो याश्चान्या नानुकीर्तिताः उत्तरापथगामिन्यः सलिलैः स्नपयन्तु माम्। वेणी गोदावरी सीता कावेरी कौङ्कडावती कृष्णा वीणा सुक्तिमती तमसा पुष्पवाहिनी ताम्रपर्णी ज्योतिरथा उत्फलोदुम्बरावती नदी वैतरणी पुण्या विदर्भा नर्मदा शुभा वितस्ता भीमरथ्या च ऐला चैव महानदी कालिंदी गोमती पुण्या नदः शोणश्च विस्तृतः। एताश्चान्याश्च वै नद्यो याश्चान्या न तु कीर्तिताः
दक्षिणापथवाहिन्यः सलिलैः स्नपयन्तु माम् क्षिप्रा चन्मण्वती पुण्या मही शुभ्रवती तथा सिन्धुरवेत्रवती चैव भोजान्तावनमालिका पूर्वभद्रा पराभद्रा उर्मिला च परद्रुमा ख्याता वेत्रवती चैव चापदासीति विस्तृता प्रस्थावती कुण्डनदी नदी पुण्या सरस्वती चित्रघ्नी चेन्दुमाला च तथा मधुमती नदी उमा गुरुनदी चैव तापी च विमलोदका विमला विमलोदा च मत्तगंगा पयस्विनी एताश्चान्याश्च वै नद्यो याश्चान्या नानुकीर्तिताः तामां समभिषिञ्चन्तु पश्चिमामाश्रिताः दिशम् भागीरथी पुण्यजला प्राच्यां दिशि समाश्रिता सा तु दहतु मे पापं कीर्तिता शम्भुना धृता प्रभासञ्च प्रयागञ्च नेमिषं पुष्कराणि च गंगातीर्थं कुरुक्षेत्रं श्रीकण्ठं गौतमाश्रमं रामहृदं विनसनं रामतीर्थं तथैव च गंगाद्वारं कनखलं सोमो वै यत्र चोत्थितः कपालमोचनं तीर्थं जम्बूमार्गं च विश्रुतं सुवर्णबिन्दुं विख्यातं तथा कनकपिङ्गलं दशाश्वमेधिकं चैव पुण्याश्रमविभूषितं बदरी चैव विख्याता नरनारायणाश्रमः विख्यातं फल्गुतीर्थं च तीर्थं चन्द्रवटं तथा कोकामुखं पुण्यतमं गंगासागरमेव च मगधेषु तपोदश्च गंगोद्भेदश्च विस्तृतः तीर्थान्येतानि पुण्यानि सेवितानि महर्षिभिः मां प्लावयन्तु सलिलैः यानि मे कीर्तितानि वै सूकरं योगमार्गं च श्वेतदीपं तथैव च ब्रह्मतीर्थं रामतीर्थं बाजिमेधशतोपमं धारासम्पातसंयुक्ता गंगा किल्बिषनाशिनी गंगा वैकुण्ठकेदारं सूकरोद्भेदनं परं तक्षापमोचनं तीर्थं पुनन्त्वेतानि किल्बिषात् धर्मार्थकामविषयो यशः प्राप्तिः समोदमः वरुणेशोऽथ धनदो यमो नियम एव च कालो नयः सन्नतिश्च क्रोधो मोह क्षमा धृतिः विद्युतो भ्राण्य यथौषध्यः प्रमादोन्माद विग्रहाः यक्षाः पिशाचा गन्धर्वाः किन्नराः सिद्धचारणाः नक्तञ्चराः खेचरिणो दंष्ट्रिणः प्रियविग्रहाः लम्बोदराश्च बलिनः पिङ्गाक्षा विश्वरूपिणः मरुतः सह पर्जन्याः कलात्रुटिलवाक्षणाः नक्षत्राणि ग्रहाश्चैव ऋतवः शिशिरादयः मासाहोरात्रयश्चैव सूर्याचन्द्रमसौ तथा आमोदश्च प्रमोदश्च प्रहर्षः शोक एव च रजस्तमस्तपः सत्यं शुद्धिर्बुद्धिर्धृतिः श्रुतिः रुद्राणी भद्रकाली च भद्रा ज्येष्ठा तु वारुणी भासी च कालिका चैव शाण्डिली चेति विस्तृताः आर्या कुहुः सिनीवाली भीमा चित्ररथीरतिः एकानशा च कूष्माण्डी देवी कात्यायनी च या लोहित्या जनमाता च
देवकन्यास्तु याः स्मृताः गोनन्दा देवपत्नी च मां रक्षन्तु सबान्धवम् नानाभरणवेशाश्च नानारूपाङ्किताननाः नानादेशविचारिण्यो नानाशस्त्रोपशोभिताः मेदो मज्जाप्रियाश्चैव मध्यमांसवसाप्रियाः मार्जारद्वीपिवक्त्राश्च गजसिंहनिभाननाः कङ्कवायसगृध्राणां क्रौञ्चतुल्याननास्तथा व्यालयज्ञोपवीताश्च चर्मप्रावरणास्तथा क्षतजोक्षितवक्त्राश्च खरभेरीसमस्वनाः मत्सराः क्रोधनाश्चैव प्रासादारुचिरालयाः मत्तोन्मत्तप्रमत्ताश्च प्रहरन्त्यश्च धिष्ठिताः पिङ्गाक्षाः पिङ्गकेशाश्च ततोऽन्यालूनमूर्धजाः ऊर्ध्वकेश्यः कृष्णकेश्यः श्वेतकेश्यस्तथा वराः नागायुतबलाश्चैव वायुवेगास्तथा पराः एकहस्ता एकपादा एकाक्षाः पिङ्गलामताः बहुपुत्राल्पपुत्राश्च द्विपुत्राः पुत्रमण्डिकाः मुखमण्डी विडाली च पूतना गन्धपूतना शीतवातोष्णवेताली रेवती ग्रहसंज्ञिताः प्रियहास्याः प्रियक्रोधाः प्रियवासाः प्रियंवदाः सुखप्रदा च सुखदाः सदा द्विजजनप्रियाः नक्तञ्चराः सुखोदर्काः सदा पर्वणि दारुणाः मातरो मातृवत्पुत्रं रक्षन्तु मम नित्यशः पितामहमुखोद्भूता रौद्रा रुद्राङ्गसम्भवाः कुमारस्वेदजाश्चैव ज्वरा वै वैष्णवादयः महाभीमा महावीर्या दर्पोद्भूता महाबलाः क्रोधना क्रोधनाः क्रूराः सुरविग्रहकारिणः नक्तञ्चराः केसरिणो दंष्टुणः प्रियविग्रहाः लम्बोदराः जघनिनः पिङ्गाक्षा विश्वरूपिणः सकृष्टिशूलपरिघ प्रासचरमासिपाणयः पिनाकवज्रमुसल ब्रह्मदण्डायुधप्रियाः दण्डिनः कुण्डिनः शूरा जटामुकुटधारिणः वेदवेदाङ्गकुशला नित्ययज्ञोपवीतिनः व्यालापीडाः कुण्डलिनो वीराः केयूरधारिणः नानावसनसंवीताश्चित्रमाल्यानुलेपनाः गजास्रोष्ट्रक्षमार्जार सिंहव्याघ्रनिभाननाः वराहोलूकगोमायु मृगाखुमहिषाननाः वामना विकटाः कुब्जाः करालालूनमूर्धजाः सहस्रशतश्चान्ये सहस्रजटधारिणः श्वेताः कैलाससङ्कासाः केचिद्दिनकरप्रभाः केचिज्जलदवर्णाभा नीलाञ्जनचयोपमाः एकपादा द्विपादाश्च तथा द्विशिरसोपरि निर्मांसाः स्थूलजङ्गाश्च व्यादितास्या भयङ्कराः वापीतडागकूपेषु समुद्रेषु सरित्सु च श्मशानशैलवृक्षेषु शून्यागारनिवासिनः एते ग्रहाश्च सततं रक्षन्तु मम सर्वतः महागणपतिर्नन्दी महाकालो महाबलः माहेश्वरो वैष्णवश्च ज्वरौ लोकभयावहौ
ग्रामणीश्चैव गोपालो भृङ्गरीटिर्गणेश्वरः देवश्च वामदेवश्च घण्टाकर्णः करन्धमः श्वेतमोदः कपाली च जम्भकः शत्रुतापनः मज्जनोन्मज्जनौ चोभौ सन्तापनविलापनौ निजघासो घसश्चैव स्थूणाकर्णः प्रशोषणः उल्कामाली धमधमो ज्वालामाली प्रमर्दनः संघट्टनः संकुटनः काष्ठभूतः शिवङ्करः कूष्माण्डः कुम्भमूर्धा च रोचनो वैकृतो ग्रहः अनिकेतः सुरारिघ्नः शिवश्च शिव एव च क्षेमकः पिशिताशी च सुरारिर्हरिलोचनः भीमको ग्राहकश्चैव तथैवाग्रमयो ग्रहः उपग्रहोर्यकश्चैव तथा स्कन्दग्रहोपरः चपलो समवेतालस्तामसः सुमहाकपिः हृदयोर्वर्तनश्चैडः कुण्डाशीकङ्कणप्रियः हरिश्मश्रुर्गरुत्मन्तो मनो मारुतरं हसः पार्वत्या रोषशम्भूताः सहस्राणि शतानि च शक्तिमन्तो धृतिमन्तो ब्रह्मण्याः सत्यसङ्गराः सर्वकामापहन्तारो द्विशतां च मृधे मृधे रात्रावहनि दुर्गेषु कीर्तिताः सकलैर्गुणैः तेषां गणानां पतयः सगणाः पान्तु मां सदा नारदः पर्वतश्चैव गन्धर्वाप्सरसां गणाः पितरः कारणं कार्यम् आधयो व्याधयस्तथा अगस्त्यो गालवो गार्ग्यः शक्तिर्धौम्यः पराशरः कृष्णात्रेयश्च भगवान् असितो देवलो बलः बृहस्पतिरुथत्यश्च मार्कण्डेयः श्रुतस्रवाः द्वैपायनो विदर्भश्च जैमिनिर्माठरः कठः विश्वामित्रो वसिष्ठश्च लोमसश्च महामुनिः उत्तङ्कश्चैव रैभ्यश्च पौलोमश्च द्वितस्त्रितः ऋषिर्वै कालवृक्षीयो मुनिर्मेधातिथिस्तथा सारस्वतो जवक्रीतिः कुशिको गौतमस्तथा संवरतर्षेयशृङ्गश्च स्वस्त्यात्रेयो विभाण्डकः ऋचिको जमदग्निश्च तथौर्वस्तपसान्निधिः भरद्वाजः स्थूलशिराः कश्यपः पुलः क्रतुः बृहदग्निर्हरिश्मश्रुर्विजयः कण्व एव च वैतण्डी दीर्घतापश्च वेदगाथो सुमान् शिवः अष्टावक्रो दधीचिश्च श्वेतकेतुस्तथैव च उद्दालकः क्षीरपाणिः शृङ्गी गौरमुखस्तथा अग्निवेश्यः समीकश्च प्रमुचुर्मुमुचुस्तथा एते चान्ये च ऋषयो वहवः संस्थितव्रताः मुनयः संस्थितात्मानो ये चान्ये नानुकीर्तिताः कृतवः श्लाघिनः शान्ताः शान्तिं कुर्वन्तु मे सदा त्रयोऽग्नयस्त्रयो वेदास्त्रैविद्याः कौस्तुभोमणिः उच्चैः स्रवाः श्रीमान् वैद्यो धनवन्तरिर्हरिः अमृतं गौः सुपर्णश्च दधि गौराश्च सरसपाः शुक्लाः सुमनसः कन्याः श्वेतक्षत्रं जवाक्षताः दूर्वा हिरण्यं गन्धाश्च बालव्यजनमेव च तथा प्रतिहतं चक्रं
महोक्षश्चन्दनं विषम् श्वेतो वृषः करीमत्तः सिंहो व्याघ्रो हयो गिरिः पृथिवी चोद्धृता लाजा ब्राह्मणा मधुपायसम् स्वस्तिको वर्धमानश्च नन्द्यावरतः प्रियङ्गवः श्रीफलं गोमयं मत्स्यो दुन्दुभिः पटः स्वनः ऋषिपत्न्यश्च कन्याश्च श्रीमद्भद्रासनं धनुः रोचना रुचकश्चैव नदीनां संगमोदकम् सुपर्णाः शतपत्राश्च चकोरा जीवजीविकाः नन्दीमुखो मयूरश्च बद्धमुक्ता मणिध्वजाः आयुधानि प्रशस्तानि कार्यसिद्धिकराणि च पुण्यं वै विगतक्लेशं श्रीमद्वै मङ्गलान्वितं रामेणोदाहृतं पूर्वम् आयुः श्रीजयकाङ्क्षिणा य इदं श्रावयेत् विद्वांस् तथैव शृणुयान्नरः मङ्गलाष्टशतं स्नातो जपन् पर्वणि पर्वणि बदबन्धपरिक्लेशं व्याधिशोकपराभवम् न च प्राप्नोति वैकल्यं परत्रेह च सरमदम् धन्यं यशस्यमायुष्यं पवित्रं वेदसंमितम् श्रीमत्स्वर्ग्यं सदा पुण्यम् अपत्यजननं शिवम् शुभं क्षेमकरं नृणां मेधाजननमुत्तमम् सर्वरोगप्रशमनं स्वकीर्तिकुलवर्धनम् श्रद्दधानोदयोपेतो यः पठेत् आत्मवान्नरः सर्वपापविशुद्धात्मा लभते च शुभां गतिम् श्रद्दधानोदयोपेतो यः पठेत् आत्मवान्नरः सर्वपापविशुद्धात्मा लभते च शुभां गतिम्। स्वस्ति श्री महाभारते खिलभागे हरिवंशे विष्णुपर्वणि बलदेवान्निकं नाम नवाधिकशततमोत्सवः। ॐ नमो भगवते वासुदेवाय।